श्रीगणेशाय नमः। अथ श्री शिवकृतं दुर्गा स्तोत्रम्। रक्ष रक्ष महादेवी दुर्गे दुर्गतिनाशिनी मां भक्तमनुरक्तं च शत्रुग्रस्तं कृपामयि विष्णुमाये महाभागे नारायणि सनातनी ब्रह्मस्वरूपे परमे नित्यानन्दस्वरूपिणी त्वं च ब्रह्मादिदेवानाम् अम्बिके जगदम्बिके त्वं साकारे च गुणतो निराकारे च निर्गुणात् मायया पुरुषस्त्वं च मायया प्रकृतिः स्वयं तयोः परं ब्रह्म परं त्वं बिभर्षि सनातनी वेदानां जननी त्वं च सावित्री च परात्परा वैकुण्ठे च महालक्ष्मीः सर्वसम्पत्स्वरूपिणी मर्त्यलक्ष्मीश्च क्षीरोदे कामिनी शेषशायिनः स्वर्गेषु स्वर्गलक्ष्मीस्त्वं राजलक्ष्मीश्च भूतले नागादिलक्ष्मीः पाताले गृहेषु गृहदेवता सर्वसस्य स्वरूपा त्वं सर्वैश्वर्यविधायिनी रागाधिष्ठात्रिदेवी त्वं ब्रह्मणश्च सनातनी प्राणानामधिदेवी त्वं कृष्णस्य परमात्मनः गोलोके च स्वयं राधा श्रीकृष्णस्यैव वक्षसि गोलोकाधिष्ठाता देवी वृन्दावन वने वने श्रीरासमण्डले रम्या वृन्दावन विनोदिनी शतशृङ्गाधिदेवी त्वं नाम्ना चित्रावलीति च दक्षकन्या कुत्र कल्पे च शैलजा देवमातातिथिस्त्वं च सर्वाधारा वसुन्धरा त्वमेव गङ्गा तुलसी त्वं च स्वाहा स्वधा सती त्वं दशांशांशकलया सर्वदेवादियोषितः स्त्रीरूपं चापि पुरुषं देवी त्वं च नपुंसकं वृक्षाणां वृक्षरूपा त्वं सृष्टौ चाङ्कुररूपिणी वहनौ च दाहिका शक्तिर्जले शैत्यस्वरूपिणी सूर्ये तेजस्वरूपा च प्रभारूपा च सन्ततं गन्धरूपा च भूमौ च आकाशे शब्दरूपिणी शोभास्वरूपा चन्द्रे च पद्मसङ्घे च निश्चितं सृष्टौ सृष्टिस्वरूपा च पालने परिपालिका महामारी च संहारे जले च जलरूपिणी क्षुत्त्वं दया त्वं निद्रा त्वं तृष्णा त्वं बुद्धिरूपिणी तुष्टिस्त्वं चापि पुष्टिस्त्वं श्रद्धा त्वं च क्षमा स्वयं शान्तिस्त्वं च स्वयं भ्रान्तिः कान्तिस्त्वं कीर्तिरेव च लज्जा त्वं च तथा माया भुक्तिमुक्तिस्वरूपिणी सर्वशक्तिस्वरूपा त्वं सर्वसम्पत्प्रदायिनी वेदे निर्वचनीया त्वं त्वां न जानाति कश्चन सहस्रवक्त्रस्त्वां स्तोतुं न शक्तः सुरेश्वरी वेदाः न शक्तः को विद्वान् न च शक्ता सरस्वती स्वयं विधाता शक्तो न च विष्णुः सनातनः किं स्तौमि पञ्चवक्त्रेण रणत्रस्तो महेश्वरी कृपां कुरु महामाये मम शत्रुक्षयं कुरु। श्री दुर्गार्पणमस्तु। रक्ष रक्ष महादेवी दुर्गे दुर्गतिनाशिनी मां भक्तमनुरक्तं च शत्रुग्रस्तं कृपामयि विष्णुमाये महाभागे नारायणि सनातनी ब्रह्मस्वरूपे परमे। नित्यानन्दस्वरूपिणी त्वं च ब्रह्मादिदेवानाम् अम्बिके जगदम्बिके त्वं साकारे च गुणतो निराकारे च निर्गुणात् मायया पुरुषस्त्वं च मायया प्रकृतिः स्वयं तयोः परं ब्रह्म परं त्वं बिभर्षि सनातनी वेदानां जननी त्वं च सावित्री च परात्परा वैकुण्ठे च महालक्ष्मीः सर्वसम्पत्स्वरूपिणी मर्त्यलक्ष्मीश्च क्षीरोदे कामिनी शेषशायिनः स्वर्गेषु स्वर्गलक्ष्मीस्त्वं राजलक्ष्मीश्च भूतले नागादिलक्ष्मीः पाताले गृहेषु गृहदेवता सर्वसस्यस्वरूपा त्वं सर्वैश्वर्यविधायिनी रागाधिष्ठात्रिदेवी त्वं ब्रह्मणश्च सनातनी प्राणानामधिदेवी त्वं कृष्णस्य परमात्मनः गोलोके च स्वयं राधा श्रीकृष्णस्यैव वक्षसि गोलोकाधिष्ठाता देवी वृन्दावनवने वने श्रीरासमण्डले रम्या वृन्दावनविनोदिनी शतशृङ्गाधिदेवी त्वं नाम्ना चित्रावलीति च दक्षकन्या कुत्र कल्पे च शैलजा देवमातातिथिस्त्वं च सर्वाधारा वसुन्धरा त्वमेव गङ्गा तुलसी त्वं च स्वाहा स्वधा सती त्वं दशांशांशकलया सर्वदेवादियोषितः स्त्रीरूपं चापि पुरुषं देवी त्वं च नपुंसकं वृक्षाणां वृक्षरूपा त्वं सृष्टौ चाङ्कुररूपिणी वहनौ च दाहिका शक्तिर्जले शैत्यस्वरूपिणी सूर्ये तेजस्वरूपा च प्रभारूपा च सन्ततं गन्धरूपा च भूमौ च आकाशे शब्दरूपिणी शोभास्वरूपा चन्द्रे च पद्मसङ्घे च निश्चितं सृष्टौ सृष्टिस्वरूपा च पालने परिपालिका महामारी च संहारे जले च जलरूपिणी क्षुत्त्वं दया त्वं निद्रा त्वं तृष्णा त्वं बुद्धिरूपिणी तुष्टिस्त्वं चापि पुष्टिस्त्वं श्रद्धा त्वं च क्षमा स्वयं शान्तिस्त्वं च स्वयं भ्रान्तिः कान्तिस्त्वं कीर्तिरेव च लज्जा त्वं च तथा माया भुक्तिमुक्तिस्वरूपिणी सर्वशक्तिस्वरूपा त्वं सर्वसम्पत्प्रदायिनी वेदे निर्वचनीया त्वं त्वां न जानाति कश्चन सहस्रवक्त्रस्त्वां स्तोतुं न शक्तः सुरेश्वरी वेदाः न शक्तः को विद्वान् न च शक्ता सरस्वती स्वयं विधाता शक्तो न च विष्णुः सनातनः किं स्तौमि पञ्चवक्त्रेण रणत्रस्तो महेश्वरी कृपां कुरु महामाये मम शत्रुक्षयं कुरु। श्रीदुर्गार्पणमस्तु। रक्ष रक्ष महादेवी दुर्गे दुर्गतिनाशिनी मां भक्तमनुरक्तं च शत्रुग्रस्तं कृपामयि विष्णुमाये महाभागे नारायणि सनातनी ब्रह्मस्वरूपे परमे नित्यानन्दस्वरूपिणी त्वं च ब्रह्मादिदेवानाम् अम्बिके जगदम्बिके त्वं साकारे च गुणतो निराकारे च निर्गुणात् मायया पुरुषस्त्वं च मायया प्रकृतिः स्वयं तयोः परं ब्रह्म परं त्वं बिभर्षि सनातनी वेदानां जननी त्वं च। सावित्री च परात्परा वैकुण्ठे च महालक्ष्मीः सर्वसम्पत्स्वरूपिणी। मर्त्यलक्ष्मीश्च क्षीरोदे कामिनी शेषशायिनः स्वर्गेषु स्वर्गलक्ष्मीस्त्वं राजलक्ष्मीश्च भूतले नागादिलक्ष्मीः पाताले गृहेषु गृहदेवता सर्वसस्यस्वरूपा त्वं सर्वैश्वर्यविधायिनी रागाधिष्ठात्रिदेवी त्वं ब्रह्मणश्च सनातनी प्राणानामधिदेवी त्वं कृष्णस्य परमात्मनः। गोलोके च स्वयं राधा श्रीकृष्णस्यैव वक्षसि गोलोकाधिष्ठाता देवी वृन्दावनवने वने श्रीरासमण्डले रम्या वृन्दावनविनोदिनी शतशृङ्गाधिदेवी त्वं नाम्ना चित्रावलीति च। दक्षकन्या कुत्र कल्पे च शैलजा देवमातातिथिस्त्वं च सर्वाधारा वसुन्धरा त्वमेव गङ्गा तुलसी त्वं च स्वाहा स्वधा सती त्वं दशांशांशकलया सर्वदेवादियोषितः स्त्रीरूपं चापि पुरुषं देवी त्वं च नपुंसकं वृक्षाणां वृक्षरूपा त्वं सृष्टौ चाङ्कुररूपिणी वहनौ च दाहिका शक्तिर्जले शैत्यस्वरूपिणी सूर्ये तेजस्वरूपा च प्रभारूपा च सन्ततं गन्धरूपा च भूमौ च आकाशे शब्दरूपिणी शोभास्वरूपा चन्द्रे च पद्मसङ्घे च निश्चितं सृष्टौ सृष्टिस्वरूपा च पालने परिपालिका महामारी च संहारे जले च जलरूपिणी क्षुत्त्वं दया त्वं निद्रा त्वं तृष्णा त्वं बुद्धिरूपिणी तुष्टिस्त्वं चापि पुष्टिस्त्वं श्रद्धा त्वं च क्षमा स्वयं शान्तिस्त्वं च स्वयं भ्रान्तिः कान्तिस्त्वं कीर्तिरेव च लज्जा त्वं च तथा माया भुक्तिमुक्तिस्वरूपिणी सर्वशक्तिस्वरूपा त्वं सर्वसम्पत्प्रदायिनी वेदे निर्वचनीया त्वं त्वां न जानाति कश्चन सहस्रवक्त्रस्त्वां स्तोतुं न शक्तः सुरेश्वरी वेदाः न शक्तः को विद्वान् न च शक्ता सरस्वती स्वयं विधाता शक्तो न च विष्णुः सनातनः। किं स्तौमि पञ्चवक्त्रेण रणत्रस्तो महेश्वरी कृपां कुरु महामाये मम शत्रुक्षयं कुरु। श्रीदुर्गार्पणमस्तु। रक्ष रक्ष महादेवी दुर्गे दुर्गतिनाशिनी मां भक्तमनुरक्तं च शत्रुग्रस्तं कृपामयि विष्णुमाये महाभागे नारायणि सनातनी ब्रह्मस्वरूपे परमे नित्यानन्दस्वरूपिणी त्वं च ब्रह्मादिदेवानाम् अम्बिके जगदम्बिके त्वं साकारे च गुणतो निराकारे च निर्गुणात् मायया पुरुषस्त्वं च मायया प्रकृतिः स्वयं तयोः परं ब्रह्म परं त्वं बिभर्षि सनातनी वेदानां जननी त्वं च सावित्री च परात्परा वैकुण्ठे च महालक्ष्मीः सर्वसम्पत्स्वरूपिणी। मर्त्यलक्ष्मीश्च क्षीरोदे कामिनी शेषशायिनः स्वर्गेषु स्वर्गलक्ष्मीस्त्वं राजलक्ष्मीश्च भूतले नागादिलक्ष्मीः पाताले गृहेषु गृहदेवता। सर्वसस्यस्वरूपा त्वं सर्वैश्वर्यविधायिनी। रागाधिष्ठात्रिदेवी त्वं ब्रह्मणश्च सनातनी। प्राणानामधिदेवी त्वं कृष्णस्य परमात्मनः। गोलोके च स्वयं राधा श्रीकृष्णस्यैव वक्षसि। गोलोकाधिष्ठाता देवी वृन्दावनवने वने। श्रीरासमण्डले रम्या वृन्दावनविनोदिनी। शतशृङ्गाधिदेवी त्वं नाम्ना चित्रावलीति च। दक्षकन्या कुत्र कल्पे च शैलजा। देवमातातिथिस्त्वं च सर्वाधारा वसुन्धरा। त्वमेव गङ्गा तुलसी त्वं च स्वाहा स्वधा सती। त्वं दशांशांशकलया सर्वदेवादियोषितः। स्त्रीरूपं चापि पुरुषं देवी त्वं च नपुंसकं। वृक्षाणां वृक्षरूपा त्वं सृष्टौ चाङ्कुररूपिणी। वहनौ च दाहिका शक्तिर्जले शैत्यस्वरूपिणी। सूर्ये तेजस्वरूपा च प्रभारूपा च सन्ततं। गन्धरूपा च भूमौ च आकाशे शब्दरूपिणी। शोभास्वरूपा चन्द्रे च पद्मसङ्घे च निश्चितं। सृष्टौ सृष्टिस्वरूपा च पालने परिपालिका। महामारी च संहारे जले च जलरूपिणी। क्षुत्त्वं दया त्वं निद्रा त्वं तृष्णा त्वं बुद्धिरूपिणी। तुष्टिस्त्वं चापि पुष्टिस्त्वं श्रद्धा त्वं च क्षमा स्वयं। शान्तिस्त्वं च स्वयं भ्रान्तिः कान्तिस्त्वं कीर्तिरेव च। लज्जा त्वं च तथा माया भुक्तिमुक्तिस्वरूपिणी। सर्वशक्तिस्वरूपा त्वं सर्वसम्पत्प्रदायिनी। वेदे निर्वचनीया त्वं त्वां न जानाति कश्चन। सहस्रवक्त्रस्त्वां स्तोतुं न शक्तः सुरेश्वरी। वेदाः न शक्तः को विद्वान् न च शक्ता सरस्वती। स्वयं विधाता शक्तो न च विष्णुः सनातनः। किं स्तौमि पञ्चवक्त्रेण रणत्रस्तो महेश्वरी। कृपां कुरु महामाये मम शत्रुक्षयं कुरु। श्रीदुर्गार्पणमस्तु। रक्ष रक्ष महादेवी दुर्गे दुर्गतिनाशिनी। मां भक्तमनुरक्तं च शत्रुग्रस्तं कृपामयि। विष्णुमाये महाभागे नारायणि सनातनी। ब्रह्मस्वरूपे परमे नित्यानन्दस्वरूपिणी। त्वं च ब्रह्मादिदेवानाम् अम्बिके जगदम्बिके। त्वं साकारे च गुणतो निराकारे च निर्गुणात्। मायया पुरुषस्त्वं च मायया प्रकृतिः स्वयं। तयोः परं ब्रह्म परं त्वं बिभर्षि सनातनी। वेदानां जननी त्वं च सावित्री च परात्परा। वैकुण्ठे च महालक्ष्मीः सर्वसम्पत्स्वरूपिणी। मर्त्यलक्ष्मीश्च क्षीरोदे कामिनी शेषशायिनः। स्वर्गेषु स्वर्गलक्ष्मीस्त्वं राजलक्ष्मीश्च भूतले। नागादिलक्ष्मीः पाताले गृहेषु गृहदेवता। सर्वसस्यस्वरूपा त्वं सर्वैश्वर्यविधायिनी। रागाधिष्ठात्रिदेवी त्वं ब्रह्मणश्च सनातनी। प्राणानामधिदेवी त्वं कृष्णस्य परमात्मनः। गोलोके च स्वयं राधा श्रीकृष्णस्यैव वक्षसि। गोलोकाधिष्ठाता देवी वृन्दावनवने वने श्रीरासमण्डले रम्या वृन्दावनविनोदिनी शतशृङ्गाधिदेवी त्वं नाम्ना चित्रावलीति च। दक्षकन्या कुत्र कल्पे च शैलजा देवमातातिथिस्त्वं च सर्वाधारा वसुन्धरा। त्वमेव गङ्गा तुलसी त्वं च स्वाहा स्वधा सती त्वं दशांशांशकलया सर्वदेवादियोषितः। स्त्रीरूपं चापि पुरुषं देवी त्वं च नपुंसकं वृक्षाणां वृक्षरूपा त्वं सृष्टौ चाङ्कुररूपिणी। वहनौ च दाहिका शक्तिर्जले शैत्यस्वरूपिणी सूर्ये तेजस्वरूपा च प्रभारूपा च सन्ततं गन्धरूपा च भूमौ च आकाशे शब्दरूपिणी। शोभास्वरूपा चन्द्रे च पद्मसङ्घे च निश्चितं सृष्टौ सृष्टिस्वरूपा च पालने परिपालिका। महामारी च संहारे जले च जलरूपिणी। क्षुत्त्वं दया त्वं निद्रा त्वं तृष्णा त्वं बुद्धिरूपिणी। तुष्टिस्त्वं चापि पुष्टिस्त्वं श्रद्धा त्वं च क्षमा स्वयं शान्तिस्त्वं च स्वयं भ्रान्तिः कान्तिस्त्वं कीर्तिरेव च। लज्जा त्वं च तथा माया भुक्तिमुक्तिस्वरूपिणी। सर्वशक्तिस्वरूपा त्वं सर्वसम्पत्प्रदायिनी। वेदे निर्वचनीया त्वं त्वां न जानाति कश्चन। सहस्रवक्त्रस्त्वां स्तोतुं न शक्तः सुरेश्वरी। वेदाः न शक्तः को विद्वान् न च शक्ता सरस्वती। स्वयं विधाता शक्तो न च विष्णुः सनातनः। किं स्तौमि पञ्चवक्त्रेण रणत्रस्तो महेश्वरी। कृपां कुरु महामाये मम शत्रुक्षयं कुरु। श्रीदुर्गार्पणमस्तु। रक्ष रक्ष महादेवी दुर्गे दुर्गतिनाशिनी। मां भक्तमनुरक्तं च शत्रुग्रस्तं कृपामयि। विष्णुमाये महाभागे नारायणि सनातनी। ब्रह्मस्वरूपे परमे नित्यानन्दस्वरूपिणी। त्वं च ब्रह्मादिदेवानाम् अम्बिके जगदम्बिके। त्वं साकारे च गुणतो निराकारे च निर्गुणात्। मायया पुरुषस्त्वं च मायया प्रकृतिः स्वयं। तयोः परं ब्रह्म परं त्वं बिभर्षि सनातनी। वेदानां जननी त्वं च सावित्री च परात्परा। वैकुण्ठे च महालक्ष्मीः सर्वसम्पत्स्वरूपिणी। मर्त्यलक्ष्मीश्च क्षीरोदे कामिनी शेषशायिनः। स्वर्गेषु स्वर्गलक्ष्मीस्त्वं राजलक्ष्मीश्च भूतले। नागादिलक्ष्मीः पाताले गृहेषु गृहदेवता। सर्वसस्यस्वरूपा त्वं सर्वैश्वर्यविधायिनी। रागाधिष्ठात्रिदेवी त्वं ब्रह्मणश्च सनातनी। प्राणानामधिदेवी त्वं कृष्णस्य परमात्मनः। गोलोके च स्वयं राधा श्रीकृष्णस्यैव वक्षसि। गोलोकाधिष्ठाता देवी वृन्दावनवने वने श्रीरासमण्डले रम्या वृन्दावनविनोदिनी। शतशृङ्गाधिदेवी त्वं नाम्ना चित्रावलीति च। दक्षकन्या कुत्र कल्पे च शैलजा देवमातातिथिस्त्वं च सर्वाधारा वसुन्धरा। त्वमेव गङ्गा तुलसी त्वं च स्वाहा स्वधा सती। त्वं दशांशांशकलया सर्वदेवादियोषितः स्त्रीरूपं चापि पुरुषं देवी त्वं च नपुंसकं वृक्षाणां वृक्षरूपा त्वं सृष्टौ चाङ्कुररूपिणी। वहनौ च दाहिका शक्तिर्जले शैत्यस्वरूपिणी सूर्ये तेजस्वरूपा च प्रभारूपा च सन्ततं गन्धरूपा च भूमौ च आकाशे शब्दरूपिणी शोभास्वरूपा चन्द्रे च पद्मसङ्घे च निश्चितं सृष्टौ सृष्टिस्वरूपा च पालने परिपालिका महामारी च संहारे जले च जलरूपिणी। क्षुत्त्वं दया त्वं निद्रा त्वं तृष्णा त्वं बुद्धिरूपिणी तुष्टिस्त्वं चापि पुष्टिस्त्वं श्रद्धा त्वं च क्षमा स्वयं शान्तिस्त्वं च स्वयं भ्रान्तिः कान्तिस्त्वं कीर्तिरेव च लज्जा त्वं च तथा माया भुक्तिमुक्तिस्वरूपिणी सर्वशक्तिस्वरूपा त्वं सर्वसम्पत्प्रदायिनी वेदे निर्वचनीया त्वं त्वां न जानाति कश्चन सहस्रवक्त्रस्त्वां स्तोतुं न शक्तः सुरेश्वरी वेदाः न शक्तः को विद्वान् न च शक्ता सरस्वती स्वयं विधाता शक्तो न च विष्णुः सनातनः। किं स्तौमि पञ्चवक्त्रेण रणत्रस्तो महेश्वरी कृपां कुरु महामाये मम शत्रुक्षयं कुरु। श्रीदुर्गार्पणमस्तु। रक्ष रक्ष महादेवी दुर्गे दुर्गतिनाशिनी मां भक्तमनुरक्तं च शत्रुग्रस्तं कृपामयि विष्णुमाये महाभागे नारायणि सनातनी ब्रह्मस्वरूपे परमे नित्यानन्दस्वरूपिणी त्वं च ब्रह्मादिदेवानाम् अम्बिके जगदम्बिके त्वं साकारे च गुणतो निराकारे च निर्गुणात् मायया पुरुषस्त्वं च मायया प्रकृतिः स्वयं तयोः परं ब्रह्म परं त्वं बिभर्षि सनातनी वेदानां जननी त्वं च सावित्री च परात्परा वैकुण्ठे च महालक्ष्मीः सर्वसम्पत्स्वरूपिणी मर्त्यलक्ष्मीश्च क्षीरोदे कामिनी शेषशायिनः स्वर्गेषु स्वर्गलक्ष्मीस्त्वं राजलक्ष्मीश्च भूतले नागादिलक्ष्मीः पाताले गृहेषु गृहदेवता सर्वसस्यस्वरूपा त्वं सर्वैश्वर्यविधायिनी रागाधिष्ठात्रिदेवी त्वं ब्रह्मणश्च सनातनी प्राणानामधिदेवी त्वं कृष्णस्य परमात्मनः गोलोके च स्वयं राधा श्रीकृष्णस्यैव वक्षसि गोलोकाधिष्ठाता देवी वृन्दावनवने वने श्रीरासमण्डले रम्या वृन्दावनविनोदिनी शतशृङ्गाधिदेवी त्वं नाम्ना चित्रावलीति च दक्षकन्या कुत्र कल्पे च शैलजा देवमातातिथिस्त्वं च सर्वाधारा वसुन्धरा त्वमेव गङ्गा तुलसी त्वं च स्वाहा स्वधा सती त्वं दशांशांशकलया सर्वदेवादियोषितः स्त्रीरूपं चापि पुरुषं देवी त्वं च नपुंसकं वृक्षाणां वृक्षरूपा त्वं सृष्टौ चाङ्कुररूपिणी वहनौ च दाहिका शक्तिर्जले शैत्यस्वरूपिणी सूर्ये तेजस्वरूपा च। प्रभारूपा च सन्ततं गन्धरूपा च भूमौ च आकाशे शब्दरूपिणी शोभास्वरूपा चन्द्रे च पद्मसङ्घे च निश्चितं सृष्टौ सृष्टिस्वरूपा च पालने परिपालिका महामारी च संहारे जले च जलरूपिणी क्षुत्वं दया त्वं निद्रा त्वं तृष्णा त्वं बुद्धिरूपिणी तुष्टिस्त्वं चापि पुष्टिस्त्वं श्रद्धा त्वं च क्षमा स्वयं शान्तिस्त्वं च स्वयं भ्रान्तिः कान्तिस्त्वं कीर्तिरेव च लज्जा त्वं च तथा माया भुक्तिमुक्तिस्वरूपिणी सर्वशक्तिस्वरूपा त्वं सर्वसम्पत्प्रदायिनी वेदे निर्वचनीया त्वं त्वां न जानाति कश्चन सहस्रवक्त्रस्त्वां स्तोतुं न शक्तः सुरेश्वरी वेदाः न शक्तः को विद्वान् न च शक्ता सरस्वती स्वयं विधाता शक्तो न च विष्णुः सनातनः। किं स्तौमि पञ्चवक्त्रेण रणत्रस्तो महेश्वरी कृपां कुरु महामाये मम शत्रुक्षयं कुरु। श्रीदुर्गार्पणमस्तु। रक्ष रक्ष महादेवी दुर्गे दुर्गतिनाशिनी मां भक्तमनुरक्तं च शत्रुग्रस्तं कृपामयि विष्णुमाये महाभागे नारायणि सनातनी ब्रह्मस्वरूपे परमे नित्यानन्दस्वरूपिणी त्वं च ब्रह्मादिदेवानाम् अम्बिके जगदम्बिके त्वं साकारे च गुणतो निराकारे च निर्गुणात् मायया पुरुषस्त्वं च मायया प्रकृतिः स्वयं तयोः परं ब्रह्म परं त्वं बिभर्षि सनातनी वेदानां जननी त्वं च सावित्री च परात्परा वैकुण्ठे च महालक्ष्मीः सर्वसम्पत्स्वरूपिणी मर्त्यलक्ष्मीश्च क्षीरोदे कामिनी शेषशायिनः स्वर्गेषु स्वर्गलक्ष्मीस्त्वं राजलक्ष्मीश्च भूतले नागादिलक्ष्मीः पाताले गृहेषु गृहदेवता सर्वसस्यस्वरूपा त्वं सर्वैश्वर्यविधायिनी रागाधिष्ठात्रिदेवी त्वं ब्रह्मणश्च सनातनी प्राणानामधिदेवी त्वं कृष्णस्य परमात्मनः गोलोके च स्वयं राधा श्रीकृष्णस्यैव वक्षसि गोलोकाधिष्ठाता देवी वृन्दावनवने वने श्रीरासमण्डले रम्या वृन्दावनविनोदिनी शतशृङ्गाधिदेवी त्वं नाम्ना चित्रावलीति च दक्षकन्या कुत्र कल्पे च शैलजा देवमातातिथिस्त्वं च सर्वाधारा वसुन्धरा त्वमेव गङ्गा तुलसी त्वं च स्वाहा स्वधा सती त्वं दशांशांशकलया सर्वदेवादियोषितः स्त्रीरूपं चापि पुरुषं देवी त्वं च नपुंसकं वृक्षाणां वृक्षरूपा त्वं सृष्टौ चाङ्कुररूपिणी वहनौ च दाहिका शक्तिर्जले शैत्यस्वरूपिणी सूर्ये तेजस्वरूपा च प्रभारूपा च सन्ततं गन्धरूपा च भूमौ च आकाशे शब्दरूपिणी शोभास्वरूपा चन्द्रे च पद्मसङ्घे च निश्चितं सृष्टौ सृष्टिस्वरूपा च पालने परिपालिका महामारी च संहारे जले च जलरूपिणी। सुत्वं दया त्वं निद्रा त्वं तृष्णा त्वं बुद्धिरूपिणी। तुष्टिस्त्वं चापि पुष्टिस्त्वं श्रद्धा त्वं च क्षमा स्वयं। शान्तिस्त्वं च स्वयं भ्रान्तिः कान्तिस्त्वं कीर्तिरेव च। लज्जा त्वं च तथा माया भुक्तिमुक्तिस्वरूपिणी। सर्वशक्तिस्वरूपा त्वं सर्वसम्पत्प्रदायिनी। वेदे निर्वचनीया त्वं त्वां न जानाति कश्चन। सहस्रवक्त्रस्त्वां स्तोतुं न शक्तः सुरेश्वरी। वेदाः न शक्तः को विद्वान् न च शक्ता सरस्वती। स्वयं विधाता शक्तो न च विष्णुः सनातनः। किं स्तौमि पञ्चवक्त्रेण रणत्रस्तो महेश्वरी। कृपां कुरु महामाये मम शत्रुक्षयं कुरु। श्रीदुर्गार्पणमस्तु। रक्ष रक्ष महादेवी दुर्गे दुर्गतिनाशिनी। मां भक्तमनुरक्तं च शत्रुग्रस्तं कृपामयि। विष्णुमाये महाभागे नारायणि सनातनी। ब्रह्मस्वरूपे परमे नित्यानन्दस्वरूपिणी। त्वं च ब्रह्मादिदेवानाम् अम्बिके जगदम्बिके। त्वं साकारे च गुणतो निराकारे च निर्गुणात्। मायया पुरुषस्त्वं च मायया प्रकृतिः स्वयं। तयोः परं ब्रह्म परं त्वं बिभर्षि सनातनी। वेदानां जननी त्वं च सावित्री च परात्परा। वैकुण्ठे च महालक्ष्मीः सर्वसम्पत्स्वरूपिणी। मर्त्यलक्ष्मीश्च क्षीरोदे कामिनी शेषशायिनः। स्वर्गेषु स्वर्गलक्ष्मीस्त्वं राजलक्ष्मीश्च भूतले। नागादिलक्ष्मीः पाताले गृहेषु गृहदेवता। सर्वसस्य स्वरूपा त्वं सर्वैश्वर्यविधायिनी। रागाधिष्ठात्रिदेवी त्वं ब्रह्मणश्च सनातनी। प्राणानामधिदेवी त्वं कृष्णस्य परमात्मनः। गोलोके च स्वयं राधा श्रीकृष्णस्यैव वक्षसि। गोलोकाधिष्ठाता देवी वृन्दावनवने वने। श्रीरासमण्डले रम्या वृन्दावनविनोदिनी। शतशृङ्गाधिदेवी त्वं नाम्ना चित्रावलीति च। दक्षकन्या कुत्र कल्पे च शैलजा। देवमातातिथिस्त्वं च सर्वाधारा वसुन्धरा। त्वमेव गङ्गा तुलसी त्वं च स्वाहा स्वधा सती। त्वं दशांशांशकलया सर्वदेवादियोषितः। स्त्रीरूपं चापि पुरुषं देवी त्वं च नपुंसकं। वृक्षाणां वृक्षरूपा त्वं सृष्टौ चाङ्कुररूपिणी। वहनौ च दाहिका शक्तिर्जले शैत्यस्वरूपिणी। सूर्ये तेजस्वरूपा च प्रभारूपा च सन्ततं। गन्धरूपा च भूमौ च आकाशे शब्दरूपिणी। शोभास्वरूपा चन्द्रे च पद्मसङ्घे च निश्चितं। सृष्टौ सृष्टिस्वरूपा च पालने परिपालिका। महामारी च संहारे जले च जलरूपिणी। क्षुत्वं दया त्वं निद्रा त्वं तृष्णा त्वं बुद्धिरूपिणी। तुष्टिस्त्वं चापि पुष्टिस्त्वं श्रद्धा त्वं च क्षमा स्वयं। शान्तिस्त्वं च स्वयं भ्रान्तिः कान्तिस्त्वं कीर्तिरेव च। लज्जा त्वं च तथा माया। भुक्तिमुक्तिस्वरूपिणी। सर्वशक्तिस्वरूपा त्वं सर्वसम्पत्प्रदायिनी। वेदे निर्वचनीया त्वं त्वां न जानाति कश्चन। सहस्रवक्त्रस्त्वां स्तोतुं न शक्तः सुरेश्वरी। वेदाः न शक्तः को विद्वान् न च शक्ता सरस्वती। स्वयं विधाता शक्तो न च विष्णुः सनातनः। किं स्तौमि पञ्चवक्त्रेण रणत्रस्तो महेश्वरी। कृपां कुरु महामाये मम शत्रुक्षयं कुरु। श्रीदुर्गार्पणमस्तु। रक्ष रक्ष महादेवी दुर्गे दुर्गतिनाशिनी। मां भक्तमनुरक्तं च शत्रुग्रस्तं कृपामयि। विष्णुमाये महाभागे नारायणि सनातनी। ब्रह्मस्वरूपे परमे नित्यानन्दस्वरूपिणी। त्वं च ब्रह्मादिदेवानाम् अम्बिके जगदम्बिके। त्वं साकारे च गुणतो निराकारे च निर्गुणात्। मायया पुरुषस्त्वं च मायया प्रकृतिः स्वयं। तयोः परं ब्रह्म परं त्वं बिभर्षि सनातनी। वेदानां जननी त्वं च सावित्री च परात्परा। वैकुण्ठे च महालक्ष्मीः सर्वसम्पत्स्वरूपिणी। मर्त्यलक्ष्मीश्च क्षीरोदे कामिनी शेषशायिनः। स्वर्गेषु स्वर्गलक्ष्मीस्त्वं राजलक्ष्मीश्च भूतले। नागादिलक्ष्मीः पाताले गृहेषु गृहदेवता। सर्वसस्यस्वरूपा त्वं सर्वैश्वर्यविधायिनी। रागाधिष्ठात्रिदेवी त्वं ब्रह्मणश्च सनातनी। प्राणानामधिदेवी त्वं कृष्णस्य परमात्मनः। गोलोके च स्वयं राधा श्रीकृष्णस्यैव वक्षसि। गोलोकाधिष्ठाता देवी वृन्दावनवने वने। श्रीरासमण्डले रम्या वृन्दावनविनोदिनी। शतशृङ्गाधिदेवी त्वं नाम्ना चित्रावलीति च। दक्षकन्या कुत्र कल्पे च शैलजा। देवमातातिथिस्त्वं च सर्वाधारा वसुन्धरा। त्वमेव गङ्गा तुलसी त्वं च स्वाहा स्वधा सती। त्वं दशांशांशकलया सर्वदेवादियोषितः। स्त्रीरूपं चापि पुरुषं देवी त्वं च नपुंसकं। वृक्षाणां वृक्षरूपा त्वं सृष्टौ चाङ्कुररूपिणी। वहनौ च दाहिका शक्तिर्जले शैत्यस्वरूपिणी। सूर्ये तेजस्वरूपा च प्रभारूपा च सन्ततं। गन्धरूपा च भूमौ च आकाशे शब्दरूपिणी। शोभास्वरूपा चन्द्रे च पद्मसङ्घे च निश्चितं। सृष्टौ सृष्टिस्वरूपा च पालने परिपालिका। महामारी च संहारे जले च जलरूपिणी। क्षुत्त्वं दया त्वं निद्रा त्वं तृष्णा त्वं बुद्धिरूपिणी। तुष्टिस्त्वं चापि पुष्टिस्त्वं श्रद्धा त्वं च क्षमा स्वयं। शान्तिस्त्वं च स्वयं भ्रान्तिः कान्तिस्त्वं कीर्तिरेव च। लज्जा त्वं च तथा माया भुक्तिमुक्तिस्वरूपिणी। सर्वशक्तिस्वरूपा त्वं सर्वसम्पत्प्रदायिनी। वेदे निर्वचनीया त्वं त्वां न जानाति कश्चन। सहस्रवक्त्रस्त्वां स्तोतुं न शक्तः सुरेश्वरी। वेदाः न शक्तः को विद्वान् न च शक्ता सरस्वती। स्वयं विधाता शक्तो न च विष्णुः सनातनः। किं स्तौमि पञ्चवक्त्रेण रणत्रस्तो महेश्वरि। कृपां कुरु महामाये मम शत्रुक्षयं कुरु। श्रीदुर्गार्पणमस्तु। रक्ष रक्ष महादेवी दुर्गे दुर्गतिनाशिनी मां भक्तमनुरक्तं च शत्रुग्रस्तं कृपामयि। विष्णुमाये महाभागे नारायणि सनातनी ब्रह्मस्वरूपे परमे नित्यानन्दस्वरूपिणी। त्वं च ब्रह्मादिदेवानाम् अम्बिके जगदम्बिके त्वं साकारे च गुणतो निराकारे च निर्गुणात्। मायया पुरुषस्त्वं च मायया प्रकृतिः स्वयं तयोः परं ब्रह्म परं त्वं बिभर्षि सनातनी। वेदानां जननी त्वं च सावित्री च परात्परा वैकुण्ठे च महालक्ष्मीः सर्वसम्पत्स्वरूपिणी। मर्त्यलक्ष्मीश्च क्षीरोदे कामिनी शेषशायिनः स्वर्गेषु स्वर्गलक्ष्मीस्त्वं राजलक्ष्मीश्च भूतले। नागादिलक्ष्मीः पाताले गृहेषु गृहदेवता सर्वसस्यस्वरूपा त्वं सर्वैश्वर्यविधायिनी। रागाधिष्ठात्रिदेवी त्वं ब्रह्मणश्च सनातनी प्राणानामधिदेवी त्वं कृष्णस्य परमात्मनः। गोलोके च स्वयं राधा श्रीकृष्णस्यैव वक्षसि गोलोकाधिष्ठाता देवी वृन्दावनवने वने। श्रीरासमण्डले रम्या वृन्दावनविनोदिनी शतशृङ्गाधिदेवी त्वं नाम्ना चित्रावलीति च। दक्षकन्या कुत्र कल्पे च शैलजा देवमातातिथिस्त्वं च सर्वाधारा वसुन्धरा। त्वमेव गङ्गा तुलसी त्वं च स्वाहा स्वधा सती त्वं दशांशांशकलया सर्वदेवादियोषितः। स्त्रीरूपं चापि पुरुषं देवी त्वं च नपुंसकं वृक्षाणां वृक्षरूपा त्वं सृष्टौ चाङ्कुररूपिणी। वहनौ च दाहिका शक्तिर्जले शैत्यस्वरूपिणी सूर्ये तेजस्वरूपा च प्रभारूपा च सन्ततं। गन्धरूपा च भूमौ च आकाशे शब्दरूपिणी शोभास्वरूपा चन्द्रे च पद्मसङ्घे च निश्चितं। सृष्टौ सृष्टिस्वरूपा च पालने परिपालिका महामारी च संहारे जले च जलरूपिणी। क्षुत्वं दया त्वं निद्रा त्वं तृष्णा त्वं बुद्धिरूपिणी। तुष्टिस्त्वं चापि पुष्टिस्त्वं श्रद्धा त्वं च क्षमा स्वयं शान्तिस्त्वं च स्वयं भ्रान्तिः कान्तिस्त्वं कीर्तिरेव च। लज्जा त्वं च तथा माया भुक्तिमुक्तिस्वरूपिणी। सर्वशक्तिस्वरूपा त्वं सर्वसम्पत्प्रदायिनी। वेदे निर्वचनीया त्वं त्वां न जानाति कश्चन। सहस्रवक्त्रस्त्वां स्तोतुं न शक्तः सुरेश्वरी। वेदाः न शक्तः को विद्वान् न च शक्ता सरस्वती। स्वयं विधाता शक्तो न च विष्णुः सनातनः। किं स्तौमि पञ्चवक्त्रेण रणत्रस्तो महेश्वरी। कृपां कुरु महामाये मम शत्रुक्षयं कुरु। श्रीदुर्गार्पणमस्तु।